श्रीशिवपञ्चाक्षरनक्षत्रमालास्तोत्रम् श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय धामलेशधूतकोकबन्धवे नमः शिवाय नामशेषिता नमद्भवान्धवे नमः शिवाय पामरेतरप्रधानबन्धवे नमः शिवाय तालभीतविप्रबालपालते नमः शिवाय शूलभिन्नदुष्टदक्षफालते नमः शिवाय ुनादयालवालते इष्टवस्तु मुख्यदानहेतवे नमः शिवाय दुष्टदैत्यवंशधूमकेतवे नमः शिवाय दृष्टिरक्षणाय धर्मसेतवे नमः अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपदद्रिभेदटङ्कहस्तते नमः शिवाय पापहारि दिव्यसिन्धुमस्तते नमः शिवाय िणे लसन्नमस्तते नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाय व्योमकेश रूपते नमः शिवाय चापते नमः शिवाय नाम मात्रदग्धसर्वपापते नमः शिवाय कामनैकदानहृद्दुरापते नमः शिवाय ब्रह्ममस्तकावलीनिबद्धते नमः शिवाय जिंहगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय पद्धते नमः कामनाशनाय शुद्धकर्मणेवाय सामगानजाय मानशर्मणे नमः शिवाय न्ति चाकचक्यवर्मणे नमः शिवाय सामजासुराङ्गलब्धचर्मणे नमः शिवाय जन्ममृत्युघोरदुःखहारिणे नमः शिवाय चिन्मयैकरूपदेहधारिणे नमः शिवाय मन्मनोरथावपूर्तिकारिणे नमः शिवाय सन्मनोगताय कामवैरिणे नमः शिवाय यक्षराजबन्धवे दयालवे नमः शिवाय दक्षपाणिशोभिकाञ्चनालवे नमः शिवाय ृच्छयालवेय अक्षिफालवेद पूततालवे नमः शिवाय दक्षहस्तनिष्ठजातवेदसे नमः शिवाय अक्षरात्मने न मद्विडौजसे नमः शिवाय ितप्रकाशितात्मतेजसे नमः शिवाय उक्षराजवाहते सताङ्गते नमः शिवाय राजताचलेन्द्रसानुवासिने नमः शिवाय राजमाननित्यमन्दहासिने नमः शिवाय राजकोरकावतं सभासिने नमः शिवाय राजराजमित्रताप्रकाशिने दीनमानवालिकामधेन वे नमः शिवाय सूनबाणदाहकृत्कृशानवे नमः शिवाय नुरागभक्तरत्नसानवे नमः शिवाय दानबान्धकारचण्डभानवे नमः शिवाय सर्वमङ्गलाकुचाग्रशायिने नमः शिवाय सर्वदेवतागणातिशायिने पूर्वदेवनाशसंविधायिने नमः शिवाय सर्वमन्मनोजभङ्गदायिने नमः शिवाय लोकभक्तितोऽपि भक्तपोषिणे नमः शिवाय मा